प्रिय दोस्तों नमस्कार। आज की इस वीडियो में मैं आपको परम कल्याणकारी सभी मनोरथों को पूरा करने वाले अपराजिता स्तोत्र का पाठ सुनाने जा रहा हूँ। तो चलिए हम अपराजिता स्तोत्र का पाठ करते हैं। अपराजिता स्तोत्र का पाठ प्रारंभ करने से पहले हम इसका विनियोग करेंगे। विनियोग करने के लिए हाथ में जल लें। ओम अस्यायः वैष्णव्यायः परायः अजितायः महाविद्यायः वामदेव बृहस्पतिमार्कण्डेयाय ऋषयः गास्त्रुग्धिगानुष्ठुब्रेहति छन्दासि लक्ष्मीनृसिंहो देवता। ओम क्लीं श्रीं ह्रीं बीजं हुं शक्तिः सकलकामना सिद्ध्यर्थम अपराजिता बृहद मंत्र पाठे विनियोगः। अब इस जल को भूमि पर छोड़ दें। ध्यानः। ओम नीलोत्पलदलश्यामा भुजंगाभरणनिव्वतां शुद्धस्फटिककंसकाशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवीं वैष्णवीम् अपराजितां बालेन्दुशेखां देवी वरदाभायादिनीं नमस्कृत्य पपाठैनां मार्कण्डेय महातपाः। मार्कण्डेय उवाच शृणुष्वमनुयः सर्वे सर्वकामार्थिसिद्धिदाम् असिद्धसाधिनीं देवीं वैष्णवी अपराजितां वैष्णुरीयमानुपप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धे विष्णुः परमवल्लभः नानया सदृशं किञ्चित् दुष्टा नाम्नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीय प्रशस्ता वा साक्षात् सद्गुणाश्रया। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि व्याभ्यापरमाजितं यथाशक्ति मार्मकी वत्स रजोगुणमयी मता सर्वसत्त्वमयी सक्षा सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामधुदा वत्स शृण्वस्त्वां व्रतिमिते यस्या प्रणश्यते पुष्पं गर्भो वा पतते यदि भ्रीयते बालको यस्याः काग्बन्ध्या च या भवेत् धारयेघा इमां विधा मेतै दोषेण लिप्यते गर्भिणी जीवत्सात्स्या पुत्रिणी स्यान्न संशयः भुर्जपत्रेतिमां विद्यां लिखित्वा गन्धचन्दने सुभगा पुत्रिणी भवेत् रजे राजकुले दूते नित्यं तस्य जयो भवेत् शास्त्रं वारयते व्योषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां न नाशिनी सर्वदेहिनाम् इत्येषा कथिता विद्या अभयाख्या पराजिता एतस्याः स्मृतिः मात्रेण भयं क्वापि न जायते नोपसर्गा न रोगाश्च न योधा नापि तस्करः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः यक्षराक्षसवेताला न शाकिन्यो न चग्रः अन्ग्रे भयं न वाताच्च न समुद्रा न वैविशात् कामणं वा सत्तुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमधापि वा न किञ्चित् प्रभवेत्त यत्रैषा वर्तते भया पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशेव वर्तते वा भयः पुमान् हृदयः विन्यसेदेतां ध्याय देवीं चतुर्भुजां रक्ताल्याम्बरधरां पद्मरागसम्प्रभां पाशाकुशाभयवरै अलङ्कृतसुविग्रहां
सात्केभ्यः प्रयच्छन्ति मन्त्रवर्णामृतान्यपि नातः परतरं किञ्चित् द्वाशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा प्रातः कुमारिकाः पूज्या खाद्यैराभरणैरपि तादिदं वाचनीयं स्यात् प्रतीया प्रियते तु माम् ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सदृष्टप्रश्मनि सर्वशत्रुक्षयङ्करी दारिद्र्यदुःखशमनीं दुर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वराक्षसां डाकिनी शाकिनी स्कन्ध कुष्माण्डानां च नाशिनी महारौद्रीं महाशक्ति सगः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपते तामहं ते प्रवक्ष्यामि सावधानमनः शृणु एकाह्विकं द्वाहिकं च चातुर्थिकधर्मासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्थमासिकं पांचमासिक षड्मासिक वातिकपैत्युकज्वरं श्रैष्मिकं सानिपातिकं तथैव सततज्वरं मौहूर्तिकं पौत्तिकं शीतज्वरं विषमज्वरं द्वाहिकं त्रैहिकं चैव ज्वरमेकाहिकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता यत् एवागतं पापं तत्रैव प्रतिगच्छत् स्वाहेत्योम अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा ऋषिलोकेषु विद्यते तमोगुणमयी साक्षात् द्रोधिशक्तिरियं मता कृतान्तोऽपि यतो भीतः पाद्युले व्यवस्थितः मूलाधारे न्यसेदेतां रात्रावेन च संस्मरेत् नीलजितमुत्सङ्काशां तडित्कपिलकेशिकाम् उद्दादित्यशङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतिं व्याघ्रचार्मपरिधानां किङ्किणीजालमण्डितं धावन्ति गगनस्यान्तः पादुकाहितपादका दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्याक्त्वक्त्रां ललज्जिह्वां भ्रूकुटीकुटिलालकां स्वभक्तद्वेषितां रक्तां पिबन्ति पानपात्रतः स्वभक्तद्वेषिणां रक्तं पिबन्ति पानपात्रतः सप्तधातून् शोषयन्ति क्रूरदृक्षा विलोकनात् त्रिशूलेन च लज्जिह्वां कीलयन्ति मुहुर्मुहुः पाशेन बद्धातं साधमानवन्ति तन्दिके अर्धरात्रस्य समये देवीं ध्याये महाबलां यस्य यस्य वदेन्नाम जपेन्मन्त्रनिशान्तके तस्य तस्य यथावस्था कुरुते सापि योगिनी ॐ बले महाबले असिद्धिसाधनी स्वाहेति अमोघां पठितं सिद्धां श्रीवैष्णवी श्रीमत्पराजितां विद्यां ध्यायते दुःस्वप्ने दुरारिष्टे च दुर्निमिते तथैव च व्यवहारे भवत्सिद्धिः पठेद्विघोपशान्तये यदत्र पाठे जगदम्बिके मया विसर्गबिन्दक्षरमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायतां तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशासै नमो नमः शृणुस्वं मनुयः सर्वे सर्वकामार्थिसिद्धिदाम् असिद्धसाधिनीं देवीं वैष्णवी अपराजितां वैष्ठुरीयमानुपप्रोक्ता सर्वकामफलप्रदा
सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धे विष्णुः परमवल्लभः नानया सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीय प्रशस्ता वा साक्षात् सद्गुणाश्रया। ॐ शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि व्याभ्यापरमाजितं यथाशक्ति मार्मकी वत्स रजोगुणमये मता सर्वसत्त्वमयी सक्षा सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामधुदा वत्स शृण्वस्त्वां व्रतिमिते यस्या प्रणश्यते पुष्पं गर्भो वा पतते यदि भ्रीयते बालको यस्यः काग्बन्ध्या च या भवेत् धारयेघा इमां विधा मेतै दोषै न लिप्यते गर्भिणी जीवत्सात्स्या पुत्रिणी स्यान्न संशयः भुर्जपत्रेतिमां विद्यां लिखित्वा गन्धचन्दने सुभगा पुत्रिणी भवेत् रजे राजकुले दूते नित्यं तस्य जयो भवेत् शास्त्रं वारयते व्योषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां न नाशिनी सर्वदेहिनाम् इत्येषा कथिता विद्या अभयाख्या पराजिता एतस्याः स्मृतिः मात्रेण भयं क्वापि न जायते नोपसर्गा न रोगाश्च न योधा नापि तस्करः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः यक्षराक्षसवेताला न शाकिन्यो न च ग्रहा अन्ग्रे भयं न वाताच्च न समुद्रा न वैविशात् कामणं वा सत्तुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमधापि वा न किञ्चित् प्रभवेत्त यत्रैषा वर्तते भया पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशेव वर्तते वा भयः पुमान् हृदयः विन्यसेदेतां ध्यायदेवीं चतुर्भुजां रक्ताल्याम्बरधरां पद्मरागसम्प्रभां पाशाकुशाभयवरै अलङ्कृतसुविग्रहां सात्केभ्यः प्रयच्छन्ति मन्त्रवर्णामृतान्यपि नातः परतरं किञ्चित् द्वाशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा प्रातः कुमारिकाः पूज्या खाद्यैराभरणैरपि तादिदं वाचनीयं स्यात् प्रतीया प्रियते तु माम् ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सदृष्टप्रश्मनि सर्वशत्रुक्षयङ्करी दारिद्र्यदुःखशमनीं दुर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वराक्षसां डाकिनी शाकिनी स्कन्ध कुष्माण्डानां च नाशिनी महारौद्रीं महाशक्ति सगः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपते तामहं ते प्रवक्ष्यामि सावधानमनः शृणु एकाह्विकं द्वाहिकं च चातुर्थिकधर्मासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्थमासिकं पांचमासिक षड्मासिक वातिकपैत्युकज्वरं श्रैष्मिकं सानिपातिकं तथैव सततज्वरं मौहूर्तिकं पौत्तिकं शीतज्वरं विषमज्वरं द्वाहिकं त्रैहिकं चैव ज्वरमेकाहिकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता यत् एवागतं पापं तत्रैव
प्रतिगच्छत् स्वाहेत्योम अमोघैषा महाविद्या वैष्णवी चा पराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा ऋषि लोकेषु विद्यते तमो गुणमयी साक्षात् द्रोदी शक्तिरियं मता कृतान्तोऽपि यतो भीतः पाद्युले व्यवस्थितः मूलाधारे न्यषेदेतां रात्रावेन च संस्मरेत् नीलजितमुत्सङ्काशां तडित्कपिलकेशिकाम् उद्दादित्यशङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतिं व्याघ्रचार्मपरिधानां किङ्किणीजालमण्डितं धावन्ति गगनस्यान्तः पादुकाहितपादका दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्याक्त्वक्त्रां ललज्जिह्वां भूकुटीकुटिलालकां स्वभक्तद्वेषितां रक्तां पिबन्ति पानपात्रतः स्वभक्तद्वेषिणां रक्तं पिबन्ति पानपात्रतः सप्तधातून् शोषयन्ति क्रूरदृक्षा विलोकनात् त्रिशूलेन च लज्जिह्वां कीलयन्ति मुहुर्मुहुः पाशेन बद्धातं साधमानवन्ति तन्दिके अर्धरात्रस्य समये देवीं ध्याये महाबलां यस्य यस्य वदेन्नाम जपेन्मन्त्रनिशान्तके तस्य तस्य यथावस्था कुरुते सापि योगिनी। ॐ बले महाबले असिद्धिसाधनी स्वाहेति अमोघां पठितं सिद्धां श्रीवैष्णवी श्रीमत्पराजितां विद्यां ध्यायते दुःस्वप्ने दुरारिष्टे च दुर्निमिते तथैव च व्यवहारे भवत्सिद्धिः पठेद्विघोपशान्तये यदत्र पाठे जगदम्बिके मया विसर्गविन्धक्षरिमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायतां तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशासै नमो नमः। शृणुस्वं मनुयः सर्वे सर्वकामार्थिसिद्धिदाम् असिद्धसाधिनीं देवीं वैष्णवी अपराजितां वैष्ठुरीयमानुपप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धे विष्णोः परमवल्लभः नानया सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीय प्रशस्ता वा साक्षात् सद्गुणाश्रया। ॐ शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अथातः सम्प्रवक्ष्यामि व्याभ्या परमाजितं यथाशक्ति मार्मकी वत्स रजोगुणमयी मता सर्वसत्त्वमयी सक्षा सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामधुदा वत्स शृणुष्वत्वां व्रतिमिते यस्या प्रणश्यते पुष्पं गर्भो वा पतते यदि भ्रीयते बालको यस्यः काग्बन्ध्या च या भवेत् धारयेघा इमां विधा मेतै दोषै न लिप्यते गर्भिणी जीवत्सात्स्या पुत्रिणी स्यान्न संशयः भुर्जपत्रेतिमां विद्यां लिखित्वा गन्धचन्दने सुभगा पुत्रिणी भवेत् रजे राजकुले दूते नित्यं तस्य जयो भवेत् शास्त्रं वारयते व्योषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां
न नाशिनी सर्वदेहिनाम् इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिः मात्रेण भयं क्वापि न जायते। नोपसर्गा न रोगाश्च न योधा नापि तस्करः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः। यक्षराक्षसवेताला न शाकिन्यो न च ग्रहा। अन्ग्रे भयं न वाताच्च न समुद्रा न वैविशात्। कामणं वा सत्तुकृतं वशीकरणमेव च। उच्चाटनं स्तम्भनं च विद्वेषणमधापि वा। न किञ्चित् प्रभवेत्त यत्रैषा वर्तते भया। पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशेव वर्तते वा भयः पुमान्। हृदयः विन्यसेदेतां ध्यायदेवीं चतुर्भुजां रक्ताल्याम्बरधरां पद्मरागसम्प्रभां पाशाकुशाभयवरै अलङ्कृतसुविग्रहां। सात्केभ्यः प्रयच्छन्ति मन्त्रवर्णामृतान्यपि नातः परतरं किञ्चित् द्वाशीकरणमनुत्तमं। रक्षणं पावनं चापि नात्र कार्या विचारणा। प्रातः कुमारिकाः पूज्या खाद्यैराभरणैरपि तादिदं वाचनीयं स्यात् प्रतीया प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सदृष्टप्रश्मनि सर्वशत्रुक्षयङ्करी दारिद्र्यदुःखशमनीं दुर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वराक्षसां डाकिनी शाकिनी स्कन्ध कुष्माण्डानां च नाशिनी महारौद्रीं महाशक्ति सगः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपते। तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकाह्विकं द्वाहिकं च चातुर्थिकधर्मासिकं द्वैमासिकं त्रैमासिकं तथा चतुर्थमासिकं पांचमासिक षड्मासिक वातिकपैत्युकज्वरं श्रैष्मिकं सानिपातिकं तथैव सततज्वरं मौहूर्तिकं पौत्तिकं शीतज्वरं विषमज्वरं द्वाहिकं त्रैहिकं चैव ज्वरमेकाहिकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता। यत् एवागतं पापं तत्रैव प्रतिगच्छत् स्वाहेत्योम। अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा ऋषिलोकेषु विद्यते। तमोगुणमयी साक्षात् द्रोधिशक्तिरियं मता कृतान्तोऽपि यतो भीतः पाद्युले व्यवस्थितः मूलाधारे न्यसेदेतां रात्रावेन च संस्मरेत् नीलजितमुत्सङ्काशां तडित्कपिलकेशिकाम् उद्दादित्यशङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतिं व्याघ्रचार्मपरिधानां किङ्किणीजालमण्डितं धावन्ति गगनस्यान्तः पादुकाहितपादका दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्याक्त्वक्त्रां ललज्जिह्वां भ्रूकुटीकुटिलालकां स्वभक्तद्वेषितां रक्तां पिबन्ति पानपात्रतः स्वभक्तद्वेषिणां रक्तं पिबन्ति पानपात्रतः सप्तधातून् शोषयन्ति क्रूरदृक्षा विलोकनात् त्रिशूलेन च लज्जिह्वां कीलयन्ति मुहुर्मुहुः पाशेन बद्धातं साधमानवन्ति तन्दिके अर्धरात्रस्य समये देवीं ध्याये महाबलां
यस्य यस्य वदेन्नाम जपेन्मन्त्र निशान्तके तस्य तस्य यथावस्था कुरुते सापि योगिनी। ओम बले महाबले असिद्धिसाधनी स्वाहेति अमोघां पठितं सिद्धां श्रीवैष्णवी श्रीमत्पराजितां विद्यां ध्यायते। दुःस्वप्ने दुरारिष्टे च दुर्निमिते तथैव च व्यवहारे भवत्सिद्धिः पठेद्विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दक्षरमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे संकल्पसिद्धिस्तु सदैव जायतां। तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशासै नमो नमः। शृणुस्वं मनुयः सर्वे सर्वकामार्थिसिद्धिदाम् असिद्धसाधिनीं देवीं वैष्णवी अपराजितां। वैष्णुरीयमानुपप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धे विष्णोः परमवल्लभः। नानया सदृशं किञ्चित् दुष्टानाम्नाशनं परं विद्यारहस्या कथिता वैष्णव्ये सा पराजिता। पठनीय प्रशस्ता वा साक्षात् सद्गुणाश्रया। ॐ शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि व्याभ्यापरमाजितं यथाशक्ति मार्मकी वत्स रजोगुणमयी मता सर्वसत्त्वमयी सक्षा सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामधुदा वत्स शृणुष्वत्वामृतिमिते। यस्या प्रणश्यते पुष्पं गर्भो वा पतते यदि भ्रीयते बालको यस्याः काग्बन्ध्या च या भवेत्। धारयेघा इमां विधा मेतै दोषेण लिप्यते। गर्भिणी जीवत्सात्स्या पुत्रिणी स्यान्न संशयः। भुर्जपत्रेतिमां विद्यां लिखित्वा गन्धचन्दने सुभगा पुत्रिणी भवेत्। रजे राजकुले दूते नित्यं तस्य जयो भवेत्। शास्त्रं वारयते व्योषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां न नाशिनी सर्वदेहिनाम् इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिः मात्रेण भयं क्वापि न जायते। नोपसर्गा न रोगाश्च न योधा नापि तस्करः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः। यक्षराक्षसवेताला न शाकिन्यो न चग्रहा अन्ग्रे भयं न वाताच्च न समुद्रा न वैविशात्। कामणं वा सत्तुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमधापि वा न किञ्चित् प्रभवेत्त यत्रैषा वर्तते भया। पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशेव वर्तते वा भयः पुमान्। हृदयः विन्यसेदेतां ध्याय देवीं चतुर्भुजां रक्ताल्याम्बरधरां पद्मरागसम्प्रभां पाशाकुशाभयवरै अलङ्कृतसुविग्रहां। सात्केभ्यः प्रयच्छन्ति मन्त्रवर्णामृतान्यपि नातः परतरं किञ्चित् द्वाशीकरणमनुत्तमं। रक्षणं पावनं चापि नात्र कार्या विचारणा। प्रातः कुमारिकाः पूज्या खाद्यैराभरणैरपि तादिदं वाचनीयं स्यात् प्रतिया प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां
सदृष्टप्रश्मनि सर्वशत्रुक्षयङ्करी दारिद्र्यदुःखशमनीं दुर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वराक्षसां डाकिनी शाकिनी स्कन्ध कूष्माण्डानां च नाशिनी महारौद्रीं महाशक्ति सगः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपते तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकाह्विकं द्वाहिकं च चातुर्थिकधर्मासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्थमासिकं पांचमासिक षड्मासिक वातिकपैत्युकज्वरं श्रैष्मिकं सानिपातिकं तथैव सततज्वरं मौहूर्तिकं पौत्तिकं शीतज्वरं विषमज्वरं द्वाहिकं त्रैहिकं चैव ज्वरमेकाहिकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता यत् एवागतं पापं तत्रैव प्रतिगच्छत् स्वाहेत्योम अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा ऋषिलोकेषु विद्यते तमोगुणमयी साक्षात् द्रोधिशक्तिरियं मता कृतान्तोऽपि यतो भीतः पाद्युले व्यवस्थितः मूलाधारे न्यसेदेतां रात्रावेन च संस्मरेत् नीलजितमुत्सङ्काशां तडित्कपिलकेशिकाम् उद्दादित्यशङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतिं व्याघ्रचार्मपरिधानां किङ्किणीजालमण्डितं धावन्ति गगनस्यान्तः पादुकाहितपादका दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्याक्त्वक्त्रां ललज्जिह्वां भ्रूकुटीकुटिलालकां स्वभक्तद्वेषितां रक्तां पिबन्ति पानपात्रतः स्वभक्तद्वेषिणां रक्तं पिबन्ति पानपात्रतः सप्तधातून् शोषयन्ति क्रूरदृक्षा विलोकनात् त्रिशूलेन च लज्जिह्वां कीलयन्ति मुहुर्मुहुः पाशेन बद्धातं साधमानवन्ति तन्दिके अर्धरात्रस्य समये देवीं ध्याये महाबलां यस्य यस्य वदेन्नाम जपेन्मन्त्रनिशान्तके तस्य तस्य यथावस्था कुरुते सापि योगिनी। ॐ बले महाबले असिद्धिसाधिनी स्वाहेति अमोघां पठितं सिद्धां श्रीवैष्णवी श्रीमत्पराजितां विद्यां ध्यायते दुःस्वप्ने दुरारिष्टे च दुर्निमिते तथैव च व्यवहारे भवत्सिद्धिः पठेद्विघोपशान्तये यदत्र पाठे जगदम्बिके मया विसर्गबिन्दक्षरमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे संकल्पसिद्धिस्तु सदैव जायतां तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशासै नमो नमः। शृणुस्वं मनुयः सर्वे सर्वकामार्थिसिद्धिदाम् असिद्धसाधिनीं देवीं वैष्णवी अपराजितां वैष्णुरीयमानुपप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धे विष्णुः परं वल्लभः नानया सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीय प्रशस्ता वा साक्षात् सद्गुणाश्रया। ॐ शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं
प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि व्याभ्यापरमाजितं यथा शक्तिमार्मकी वत्स रजोगुणमये मता सर्वसत्त्वमयी सक्षा सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामधुदा वत्स शृण्वस्त्वां व्रतिमिते यस्या प्रणश्यते पुष्पं गर्भो वा पतते यदि भ्रीयते बालको यस्यः काग्बन्ध्या च या भवेत् धारयेघा इमां विधा मेतै दोषै न लिप्यते गर्भिणी जीवत्सात्स्या पुत्रिणी स्यान्न संशयः भुर्जपत्रेतिमां विद्यां लिखित्वा गन्धचन्दने सुभगा पुत्रिणी भवेत् रजे राजकुले दूते नित्यं तस्य जयो भवेत् शास्त्रं वारयते व्योषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां न नाशिनी सर्वदेहिनाम् इत्येषा कथिता विद्या अभयाख्या पराजिता एतस्याः स्मृतिः मात्रेण भयं क्वापि न जायते नोपसर्गा न रोगाश्च न योधा नापि तस्करः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः यक्षराक्षसवेताला न शाकिन्यो न च ग्रहा अन्ग्रे भयं न वाताच्च न समुद्रा न वैविशात् कामणं वा सत्तुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमधापि वा न किञ्चित् प्रभवेत्त यत्रैषा वर्तते भया पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशेव वर्तते वा भयः पुमान् हृदयः विन्यसेदेतां ध्यायदेवीं चतुर्भुजां रक्ताल्याम्बरधरां पद्मरागसम्प्रभां पाशाकुशाभयवरै अलङ्कृतसुविग्रहां सात्केभ्यः प्रयच्छन्ति मन्त्रवर्णामृतान्यपि नातः परतरं किञ्चित् द्वाशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा प्रातः कुमारिकाः पूज्या खाद्यैराभरणैरपि तादिदं वाचनीयं स्यात् प्रतीया प्रियते तु माम् ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सदृष्टप्रश्मनि सर्वशत्रुक्षयङ्करी दारिद्र्यदुःखशमनीं दुर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वराक्षसां डाकिनी शाकिनी स्कन्ध कुष्माण्डानां च नाशिनी महारौद्रीं महाशक्ति सगः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपते तामहं ते प्रवक्ष्यामि सावधानमनः शृणु एकाह्विकं द्वाहिकं च चातुर्थिकधर्मासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्थमासिकं पाञ्चमासिक षड्मासिक वातिकपैत्युकज्वरं श्रैष्मिकं सानिपातिकं तथैव सततज्वरं मौहूर्तिकं पौत्तिकं शीतज्वरं विषमज्वरं द्वाहिकं त्रैहिकं चैव ज्वरमेकाहिकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता यत् एवागतं पापं तत्रैव प्रतिगच्छत् स्वाहेत्योम अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा ऋषिलोकेषु विद्यते तमोगुणमयी साक्षात् द्रोधिशक्तिरियं मता कृतान्तोऽपि यतो भीतः पाद्युले व्यवस्थितः
मूलाधारे न्यसेदेतां रात्रावेन च संस्मरेत् नीलजितमुत्सङ्काशां तडित्कपिलकेशिकाम् उद्दादित्यशङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतिं व्याघ्रचार्मपरिधानां किङ्किणीजालमण्डितं धावन्ति गगनस्यान्तः पादुकाहितपादका दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्याक्त्वक्त्रां ललज्जिह्वां भ्रूकुटीकुटिलालकां स्वभक्तद्वेषितां रक्तां पिबन्ति पानपात्रतः स्वभक्तद्वेषिणां रक्तं पिबन्ति पानपात्रतः सप्तधातून् शोषयन्ति क्रूरदृक्षा विलोकनात् त्रिशूलेन च लज्जिह्वां कीलयन्ति मुहुर्मुहुः पाशेन बद्धातं साधमानवन्ति तन्दिके अर्धरात्रस्य समये देवीं ध्याये महाबलां यस्य यस्य वदेन्नाम जपेन्मन्त्रनिशान्तके तस्य तस्य यथावस्था कुरुते सापि योगिनी। ॐ बले महाबले असिद्धिसाधनी स्वाहेति अमोघां पठितं सिद्धां श्रीवैष्णवी श्रीमत्पराजितां विद्यां ध्यायते। दुःस्वप्ने दुरारिष्टे च दुर्निमिते तथैव च व्यवहारे भवत्सिद्धिः पठेद्विघोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गविन्धक्षरमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायतां। तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशासै नमो नमः। शृणुस्वं मनुयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधिनीं देवीं वैष्णवी अपराजितां वैष्ठुरीयमानुपप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धे विष्णोः परमवल्लभः नानया सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीय प्रशस्ता वा साक्षात् सद्गुणाश्रया। ॐ शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि व्याभ्या परमाजितं यथाशक्ति मार्मकी वत्स रजोगुणमयी मता सर्वसत्त्वमयी सक्षा सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामधुदा वत्स शृणुष्वत्वां व्रतिमिते यस्या प्रणश्यते पुष्पं गर्भो वा पतते यदि भ्रीयते बालको यस्यः काग्बन्ध्या च या भवेत् धारयेघा इमां विधा मेतै दोषै न लिप्यते गर्भिणी जीवत्सात्स्या पुत्रिणी स्या न संशयः भुर्जपत्रेतिमां विद्यां लिखित्वा गन्धचन्दने सुभगा पुत्रिणी भवेत् रजे राजकुले दूते नित्यं तस्य जयो भवेत् शास्त्रं वारयते व्योषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां न नाशिनी सर्वदेहिनाम् इत्येषा कथिता विद्या अभयाख्या पराजिता एतस्याः स्मृतिः मात्रेण भयं क्वापि न जायते नोपसर्गा न रोगाश्च न योधा नापि तस्करः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः यक्षराक्षसवेताला न शाकिन्यो न च ग्रहा अन्ग्रे भयं न वाताच्च
न समुद्रा न वै विशात् कामणं वा सत्तुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमधापि वा न किञ्चित् प्रभवेत्त यत्रैषा वर्तते भया पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशेव वर्तते वा भयः पुमान् हृदयः विन्यसेदेतां ध्यायदेवीं चतुर्भुजां रक्ताल्याम्बरधरां पद्मरागसम्प्रभां पाशाकुशाभयवरै अलङ्कृतसुविग्रहां सात्केभ्यः प्रयच्छन्ति मन्त्रवर्णामृतान्यपि नातः परतरं किञ्चित् द्वाशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा प्रातः कुमारिकाः पूज्या खाद्यैराभरणैरपि तादिदं वाचनीयं स्यात् प्रतीया प्रियते तु माम् ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सदृष्टप्रश्मनि सर्वशत्रुक्षयङ्करी दारिद्र्यदुःखशमनीं दुर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वराक्षसां डाकिनी शाकिनी स्कन्ध कुष्माण्डानां च नाशिनी महारौद्रीं महाशक्ति सगः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपते तामहं ते प्रवक्ष्यामि सावधानमनः शृणु एकाह्विकं द्वाहिकं च चातुर्थिकधर्मासिकं द्वैमासिकं त्रैमासिकं तथा चतुर्थमासिकं पांचमासिक षड्मासिक वातिकपैत्युकज्वरं श्रैष्मिकं सानिपातिकं तथैव सततज्वरं मौहूर्तिकं पौत्तिकं शीतज्वरं विषमज्वरं द्वाहिकं त्रैहिकं चैव ज्वरमेकाहिकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता यत् एवागतं पापं तत्रैव प्रतिगच्छत् स्वाहेत्योम अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा ऋषिलोकेषु विद्यते तमोगुणमयी साक्षात् द्रोधिशक्तिरियं मता कृतान्तोऽपि यतो भीतः पाद्युले व्यवस्थितः मूलाधारे न्यसेदेतां रात्रावेन च संस्मरेत् नीलजितमुत्सङ्काशां तडित्कपिलकेशिकाम् उद्दादित्यशङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतिं व्याघ्रचार्मपरिधानां किङ्किणीजालमण्डितं धावन्ति गगनस्यान्तः पादुकाहितपादका दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्याक्त्वक्त्रां ललज्जिह्वां भ्रूकुटीकुटिलालकां स्वभक्तद्वेषितां रक्तां पिबन्ति पानपात्रतः स्वभक्तद्वेषिणां रक्तं पिबन्ति पानपात्रतः सप्तधातून् शोषयन्ति क्रूरदृक्षा विलोकनात् त्रिशूलेन च लज्जिह्वां कीलयन्ति मुहुर्मुहुः पाशेन बद्धातं साधमानवन्ति तन्दिके अर्धरात्रस्य समये देवीं ध्याये महाबलां यस्य यस्य वदेन्नाम जपेन्मन्त्रनिशान्तके तस्य तस्य यथावस्था कुरुते सापि योगिनी ॐ बले महाबले असिद्धिसाधनी स्वाहेति अमोघां पठितं सिद्धां श्रीवैष्णवी श्रीमत्पराजितां विद्यां ध्यायते दुःस्वप्ने दुरारिष्टे च दुर्निमिते तथैव च व्यवहारे भवत्सिद्धिः
पठेद्विघोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दक्षरमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे। सङ्कल्पसिद्धिस्तु सदैव जायतां तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशासै नमो नमः। शृणुस्वं मनुयः सर्वे सर्वकामार्थिसिद्धिदाम् असिद्धसाधिनीं देवीं वैष्णवी अपराजितां। वैष्ठुरीयमानुपप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी। सर्वैश्च पठितां सिद्धे विष्णोः परमवल्लभः। नानया सदृशं किञ्चित् दुष्टानां नाशनं परं। विद्यारहस्या कथिता वैष्णव्येषा पराजिता। पठनीय प्रशस्ता वा साक्षात् सद्गुणाश्रया। ॐ शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि व्याभ्यापरमाजितं यथाशक्ति मार्मकी वत्स रजोगुणमयी मता। सर्वसत्त्वमयी सक्षा सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता। सर्वकामधुदा वत्स शृणुष्वत्वामृतिमिते। यस्या प्रणश्यते पुष्पं गर्भो वा पतते यदि। भ्रीयते बालको यस्याः काग्बन्ध्या च या भवेत्। धारयेघा इमां विधा मेतै दोषेण लिप्यते। गर्भिणी जीवत्सात्स्या पुत्रिणी स्यान्न संशयः। भुर्जपत्रेतिमां विद्यां लिखित्वा गन्धचन्दने सुभगा पुत्रिणी भवेत्। रजे राजकुले दूते नित्यं तस्य जयो भवेत्। शास्त्रं वारयते व्योषा समरे काण्डदारुणे। गुल्मशूलाक्षिरोगाणां न नाशिनी सर्वदेहिनाम् इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिः मात्रेण भयं क्वापि न जायते। नोपसर्गा न रोगाश्च न योधा नापि तस्करः। न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः। यक्षराक्षसवेताला न शाकिन्यो न चग्रः। अन्ग्रे भयं न वाताच्च न समुद्रा न वैविशात्। कामणं वा सत्त्वकृतं वशीकरणमेव च। उच्चाटनं स्तम्भनं च विद्वेषणमधापि वा। न किञ्चित् प्रभवेत्त यत्रैषा वर्तते भया। पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा। हृदि वा द्वारदेशेव वर्तते वा भयः पुमान्। हृदयः विन्यसेदेतां ध्याय देवीं चतुर्भुजां। रक्ताल्याम्बरधरां पद्मरागसम्प्रभां। पाशाकुशाभयवरै अलङ्कृतसुविग्रहां। सात्केभ्यः प्रयच्छन्ति मन्त्रवर्णामृतान्यपि। नातः परतरं किञ्चित् द्वाशीकरणमनुत्तमं। रक्षणं पावनं चापि नात्र कार्या विचारणा। प्रातः कुमारिकाः पूज्या खाद्यैराभरणैरपि। तादिदं वाचनीयं स्यात् प्रतिया प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां। सदृष्टप्रश्मनि सर्वशत्रुक्षयङ्करी। दारिद्र्यदुःखशमनीं दुर्भाग्यव्याधिनाशिनीं। भूतप्रेतपिशाचानां यक्षगन्धर्वराक्षसां। डाकिनी शाकिनी स्कन्ध कुष्माण्डानां च नाशिनी। महारौद्रीं महाशक्ति सगः प्रत्ययकारिणीं। गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपते।
तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकाह्विकं द्वाहिकं च चातुर्थिकधर्मासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्थमासिकं पांचमासिक षड्मासिक वातिकपैत्युकज्वरं श्रैष्मिकं सानिपातिकं तथैव सततज्वरं मौहूर्तिकं पौत्तिकं शीतज्वरं विषमज्वरं द्वाहिकं त्रैहिकं चैव ज्वरमेकाहिकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता यत् एवागतं पापं तत्रैव प्रतिगच्छत् स्वाहेत्योम अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा ऋषि लोकेषु विद्यते तमो गुणमयी साक्षात् द्रोधी शक्तिरियं मता कृतान्तोऽपि यतो भीतः पाद्युले व्यवस्थितः मूलाधारे न्यसेदेतां रात्रावेन च संस्मरेत् नीलजितमुत्सङ्काशां तडित्कपिलकेशिकाम् उद्दादित्यशङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतिं व्याघ्रचार्मपरिधानां किङ्किणीजालमण्डितं धावन्ति गगनस्यान्तः पादुकाहितपादका दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्याक्त्वक्त्रां ललज्जिह्वां भ्रूकुटीकुटिलालकां स्वभक्तद्वेषितां रक्तां पिबन्ति पानपात्रतः स्वभक्तद्वेषिणां रक्तं पिबन्ति पानपात्रतः सप्तधातून् शोषयन्ति क्रूरदृक्षा विलोकनात् त्रिशूलेन च लज्जिह्वां कीलयन्ति मुहुर्मुहुः पाशेन बद्धातं साधमानवन्ति तन्दिके अर्धरात्रस्य समये देवीं ध्याये महाबलां यस्य यस्य वदेन्नाम जपेन्मन्त्रनिशान्तके तस्य तस्य यथावस्था कुरुते सापि योगिनी। ॐ बले महाबले असिद्धिसाधिनी स्वाहेति अमोघां पठितं सिद्धां श्रीवैष्णवी श्रीमत्पराजितां विद्यां ध्यायते। दुःस्वप्ने दुरारिष्टे च दुर्निमिते तथैव च व्यवहारे भवत्सिद्धिः पठेद्विघोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्दक्षरमीडितं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायतां। तव तत्त्वं न जानामि कीदृशासि महेश्वरी यादृशासि महादेवी तादृशासै नमो नमः।